शक्र उवाच शाखम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्ने कथय षण्मुख स्कन्द उवाच देव्याः कवचं सिद्धिदायकं कथयामि महाभागशृणु सर्वशुभावहम् अस्य श्रीशाखम्भरीकवचस्य स्कन्द ऋषिः शाकम्भरीदेवता अनुष्टुप्छन्दः चतुर्विधपुरुषार्थसिद्धर्थे जपे विनियोगः ध्यानं शूलं खड्गं च ढमरुं ददानामभयप्रदं सिंहासनस्थां द्यायामि देवी शाखम्भरीमहम् अथ कवचं शाकम्बरीशिरः पातु नेत्रे मे रक्तदन्तिका कर्णो रमे नन्दजः पातु नासिकां पातु पार्वती ओष्टौ पातु महाकाली महालक्ष्मीश्च मे मुखं महासरस्वती जिह्वां चामुण्डावतु मे रदां कालकण्ठसती कण्ठं भद्रकाली करद्वयं हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी नाभिं मेऽवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठ मे च चोीशा पाँ मे कटिं मे पाँ जानी जगदंबिका जंघे मे चंडिका पाँ पाद मे पा शाभवी शिप प्रकृति पाद मर्वंग रात्रि पाँ दिवा पाँ त्रिसध्यं पा शिवा

योगमं च सततं पातु मे बनशङ्करी इतीदं कवचं पुण्यं शाखं भर्याः प्रकीर्तितं यस्त्रीसन्ध्यं पठे चक्रसर्वापद्भिः समुच्यते तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदं च शं शत्रुक्षयं समाज्योतिकवचस्य पाठतः शाकिनी शाखिनी डाखिनी भूतबालाह ग्रह महाग्रहा नशंती दर्शनात्मस्था कवचम पठ स्वीदनोति धनलाभं पुष्क विद्या वाक्पटूता चापी शाखंभ्या प्रसादत आवर्तन सहस्रेण कवच सदमते तत्सर्वं प्राप्नुयात् ध्रुवम् इति श्रीस्कन्दपुराणे स्कन्दप्रोक्तं शाखम्बरीकवचं सम्पूर्णम्